श्रीमन्नारायणीयं पञ्चदशं दशकं कपिलोपदेशक मतिरिगुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृतुपरुन्धे भक्तियोगस्तु शक्तिं मगदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिमगतकङ्काराश्च मात्राश्च भूतान्यपि कृतविदसाक्षी पुरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पुरुषोऽयं यदि तु सजति तस्यान् तद्गुणास्तं भजेरन् तदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरुपात्तैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैकीर्तनाद्यैः मयि सुरसरिदोघप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहकबहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशदिः गृहसक्तो यातनामयभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽप्यकाण्ठे प्रसवगलितबोधः पीठयोल्लङ्घ्य बाल्यं पुनरपि वदमुह्यत्येव दारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाधूपगामी मयि निहितमकामं कर्मभूतपदार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवगे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां परमकिमुपभूत्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपादत्स्वभक्तिं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।